इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। महाराष्ट्रराज्ये नवम्बर मासस्य 20 दिनाङ्के एकचरणीय मतदानं, झारखण्डे च नवम्बर मासस्यैव 13-20 दिनाङ्कयोः द्विचरणीय मतदानं भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी आंकिकीय प्रौद्योगिक्याः वैश्विक रूपरेखा स्थापनस्य महत्त्वम् आम्रेडितवान्। अद्य नवदिल्ल्याम् अन्ताराष्ट्रिय दूरसञ्चार संघस्य विश्व दूरसञ्चार मानकीकरण सभायाः भारत मोबाइल कांग्रेस इत्यस्य उद्घाटनमपि अकरोत्। विदेशमन्त्री एस जयशंकरः शंघाई सहयोग संघटन इत्यस्य शिखर सम्मेलने भागग्रहीतुं पाकिस्तानस्य द्विदिवसीय यात्रायाम् इस्लामाबादं प्राप्तवान्। देशस्य रक्षाक्षमतां वर्धयितुं भारतेन अमेरिकादेशात् 31 प्रीडेटर ड्रोनिति विमानानां क्रयणस्य अनुबन्धः कृतः। अपि च ISSF विश्वचषकस्य अन्तिमद्वन्द्वे महिलानां 10 मीटरात्मक एयर राइफल इति स्पर्धायां भारतस्य लक्ष्यभेदिकया सोनम मस्कर इत्यनया रजतपदकं प्राप्तम्। अथ वार्ताः विस्तरेण। महाराष्ट्रे आगामिनः मासस्य 20 दिनाङ्के एकस्मिन् चरणे अथ च झारखण्डे 13-20 दिनाङ्कयोः द्वयोः चरणयोः विधानसभा निर्वाचने आयोजयिष्येते। तत्रैव मतगणना आगामिनः मासस्यैव 23 दिनाङ्के भविष्यति। ध्यातव्यमस्ति यत् निर्वाचनायोगेन अद्य महाराष्ट्र झारखण्ड विधानसभा निर्वाचनानां कार्यक्रमाः उद्घोषिताः। अद्य नवदिल्ल्यां निर्वाचनकार्यक्रमान् उद्घोषयन् मुख्य निर्वाचनायुक्तः राजीव कुमार समुदीरितवान् यत् 88,200 सदस्यात्मकायाः महाराष्ट्र विधानसभायाः निर्वाचनस्य अधिसूचना मासस्यास्य 22 दिनाङ्के प्रख्यापयिष्येते। तदनु प्रत्याशिनः 29 दिनाङ्कं यावत् नामाङ्कन पूर्ण प्रक्रियां कर्तुं शक्नुवन्ति। झारखण्ड राज्ये प्रथमचरणीय मतदानाय अधिसूचना अस्मिन्नेव मासे 18 दिनाङ्के प्रसारिता भविष्यति। प्रत्याशिनश्च 25 दिनाङ्के नामाङ्कनपत्रं पूरयितुं शक्नुवन्ति। एतस्मिन् राज्ये द्वितीयचरणीय मतदानाय अधिसूचना अस्य मासस्य 22 दिनाङ्के प्रसारयिष्यते। 29 दिनाङ्के च प्रत्याशिनः तत्सम्बद्धानि पत्राणि प्रपूरयितुम् अर्हाः भविष्यन्ति। निर्वाचनकार्यक्रमाणां घोषणया साकमेव उभयोः राज्ययोः आदर्शाचार संहिता क्रियान्विता जाता। आयोगेन अत्रावसरे अनेकेषु विधानसभासनेषु द्वयोः लोकसभासनयोश्च उपनिर्वाचनस्य कार्यक्रमाणां नियमावल्यः प्रसारिताः। प्रधानमन्त्रिणा नरेन्द्र मोदिना आंकिकीय प्रौद्योगिक्याः वैश्विक संरचनायाः महत्त्वम् आम्रेडितम्। तेन नवदिल्ल्याः ITU इत्याख्यायाः विश्व दूरसञ्चार मानकीकरण सभायाः इंडिया मोबाइल कांग्रेस इत्यस्य च उद्घाटनं कृतम्। सम्बोधनप्रसंगे तेनोक्तं यत् सुरक्षा सम्मान समानताश्च सर्वासां चर्चानां केन्द्रे भवेयुरिति। तेन सबलं प्रतिपादितं यत् भारतेन G20 इत्यस्याः अध्यक्षतायां विषयोऽयं समुत्थापितः। अपेक्षितश्च यत् वैश्विक संस्थानानि वैश्विक शासने अस्य महत्त्वं स्थापयन्त्विति। आज भारत टेलीकॉम और उससे जुड़ी टेक्नोलॉजी के मामले में दुनिया के सबसे हैपनिंग देशों में से एक है। भारत जहां 120 करोड़ मोबाइल फोन यूजर्स हैं, जहां 95 करोड़ इंटरनेट यूजर्स हैं, जहां दुनिया का 40% से अधिक का रियल टाइम डिजिटल ट्रांजैक्शन होता है, भारत जिसने डिजिटल कनेक्टिविटी को लास्ट माइल डिलीवरी का इफेक्टिव टूल बनाकर दिखाया है।
प्रधानमन्त्री मोदी अग्रे उक्तवान् यत् भारतदेशः आंकिकीय जन आधारभूत संरचनायाः क्षेत्रे प्राप्तानां साफल्यानुभवानां संसारेण सह वितरणाय सन्नद्धोऽस्तीति। तेनोक्तं यत् भारतदेशः 5G इत्यस्य विश्वस्मिन् सर्वातिबृहत्तरः द्वितीयः विपणिदेशः अस्ति। साम्प्रतं च प्रशासनं 6G इति प्रौद्योगिक्याः क्षेत्रेऽपि सजवं कार्यं कुर्वदस्ति। साथियों, WTSA पूरी दुनिया को कंसेंसस के जरिए एम्पावर करने की बात करता है। इंडिया पूरी दुनिया को कनेक्टिविटी के जरिए सशक्त करने की बात करती है। यानी इस इवेंट में कंसेंसस और कनेक्टिविटी भी एक साथ जुड़ी है। आप जानते हैं कि आज की कॉन्फ्लिक्ट के लिए इन दोनों का होना कितना जरूरी है। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। शंघाई सहयोग संघटन शिखर सम्मेलनम् अद्यारभ्य पाकिस्तानस्य इस्लामाबाद नगरे समारप्स्यते। विदेशमन्त्री डॉक्टर एस जयशंकरः एतस्मिन् सम्मेलने भागग्रहणाय इस्लामाबाद नगरं प्रति गतवान्। विदेशमन्त्री उक्तवान् यत् तस्य पाकिस्तानदेश यात्रा बहुविध कार्यक्रमेभ्यः अस्ति, अपि च तत्र द्विपक्षीय वार्ता नैव विधास्यते इति। राष्ट्रपतिः द्रौपदी मुर्मुः त्रयाणां राष्ट्राणां यात्रान्तर्गतम् अल्जीरिया देशस्य अल्जीयर्स इत्यत्र अद्य सिदी अब्दुल्ला विज्ञान प्रौद्योगिकी पोल विश्वविद्यालयेन राजनीति विज्ञानस्य विद्यावारिधेः उपाधिना सम्मानिता। इयम् उपाधिः अल्जीरिया देशीयेन उच्चशिक्षा वैज्ञानिक अनुसन्धान मन्त्रिणा श्री कमाल वद्दारी इत्यमुना प्रदत्ता। सिदी अब्दुल्ला विश्वविद्यालयं सम्बोधयन्ती राष्ट्रपतिः अवोचत् यत् सम्मानमिदं भारतदेशाय गौरवान्वितकरं विद्यते इति। अनया अत्रावसरे भणितं यत् शिक्षा असमानताः दूरीकरोतीति समेषां कृते च समानावसरान् प्रददाति। राष्ट्रपतिना अग्रे निगदितं यत् एतयोः राष्ट्रयोः युवानः पारस्परिक कल्याणस्य सेतुत्वेनापि कार्यं करिष्यन्ति। तावत् देशयोर्मध्ये वर्तमान सौहार्दपूर्ण सम्बन्धाः सुदृढाः भविष्यन्ति। प्राक्तनस्य राष्ट्रपतेः एपीजे अब्दुल कलाम वर्यस्य अद्य जन्मोत्सवः वर्तते। 31-19 अस्मिन्नेव दिने तस्य जन्म तमिलनाडु राज्यस्य रामेश्वरमिति क्षेत्रे अभवत्। श्री कलामः वैज्ञानिक आभियान्त्रिक्यां विशेषज्ञतां समुपलभ्य भारताय स्वदेशनिर्मितस्य अन्तरिक्षयानस्य विनिर्माणे परियोजना निदेशकत्वेन कार्यं कृतवान्। भारतस्य सह प्रक्षेपास्त्र पुरुषत्वेनापि तस्याभिधानं प्रथते। परं श्रीमता कलामवर्येण देशस्योन्नतौ शान्तेः महत्वमेव प्रतिपादितम्। अवसरेऽस्मिन् राष्ट्रपतिः, उपराष्ट्रपतिः, प्रधानमन्त्री च श्रीमते कलामाय श्रद्धासुमनानि समर्पितवन्तः। भाजपेति दलस्य पूर्वविधायकः ध्रुपदराव साइले अन्ये च जनाः ह्यः महाराष्ट्रस्य कांग्रेस प्रभारिणः रमेश चेन्नीथला इत्यस्य, महाराष्ट्रप्रदेशस्य च कांग्रेस समूहस्य अध्यक्षस्य नाना पटोले इत्यस्य उपस्थित्यां कांग्रेस दले समाविष्टवन्तः। एतस्मिन् दले मनसे दलस्य विठ्ठल लोखण्डकरः, भाजपेति दलस्य पूर्वविधायकः अविनाश घाटेः, राकांपा दलस्य कमाल फारूखी, उमर फारूखी इत्येतैः सह अन्ये च जनाः प्रविष्टवन्तः। रेलमन्त्रिणा अश्विनी वैष्णवेन अद्य महाराष्ट्रस्य देवलाली दानापुरयोः मध्ये प्रचाल्यमानाय नवीन विशिष्ट रेलयानाय दृश्यश्रव्य परान्तर्जालीय माध्यमेन हरितध्वजः प्रदर्शितः। राष्ट्रस्य रक्षाक्षमतां संवर्धनाय अमेरिका भारताभ्याम् 31 MQ-9B प्रिडेटर ड्रोन इत्यस्य क्रयणाय अनुबन्धपत्राणि हस्ताक्षरितानि। अनुबन्धस्य लक्ष्यमस्ति यत् देशस्य परिचालनतत्परतया सह सैन्यशक्तेः परिवर्धनाय च क्रयणोपक्रमेऽस्मिन् MQ-9B स्काई गार्जियन इति अथ सी गार्जियन ड्रोन इत्यनयोः च त्रिभ्यः सेनाभ्यः क्रयणमपि सम्मिलितं वर्तते।
भारतीय लक्ष्यभेदिकया सोनम उत्तम मस्कर इत्यनया ISSF इति अस्य वर्षस्य नवदिल्ल्यां क्रीड्यमानायां विश्वचषकस्पर्धायां महिलानां 10 मीटरात्मक एयर राइफलेति भुसुण्ड्याः लक्ष्यभेदनस्पर्धायां रजतपदकं विजितम् इति वार्ताः।